श्री वेंकटेशः श्रीवासो लक्ष्मीपतिरमाय नमः। अमृतांसो जगद्वंजो गोविंदा शाश्वता प्रभुः शेषाद्रिनिलयो देवः केशवो मधुसूदनः अमृतो माधवः कृष्णः श्रीहरिज्ञानभञ्जरः श्रीवत्सवत्स सर्वेशो गोपालः पुरुषोत्तमः गोपीश्वरः परञ्ज्योति वैकुण्ठपतिरव्यया सुधाधनुर्यादवेन्द्रो नित्ययौवनरूपवान् चतुर्वेदात्मको विष्णुः रचितः पद्मिनीप्रियः धरापदे सुरपदे निर्मलो देवपूजितः चतुर्भुजा चक्रधरा श्रीधामा त्रिगुणाश्रयः निर्विकल्पो निष्कलङ्को निराटङ्को निरञ्जनः निराभासो नित्यतृप्तो निर्गुणो निर्भद्रवः गदाधराशार्गपाणिर्नन्दकी शङ्खधारकः अनेकमूर्तिरव्यक्तः कटिहस्तो वरप्रदः अनेकात्मा दीनबन्धुरात्ता लोकाभयप्रदः आकाशराजवरदो योगी हृत्पदमन्दिरः दामोदरो जगत्पालः पापाग्ना भक्तवचलः त्रिविक्रमशिंशुमारो जटामकुटशोभितः शङ्खमज्ज्वल्लसन्मञ्जु किङ्किण्याढ्यकरण्डकः नीलमेघश्यामतनुबिल्लपत्रार्चनप्रियः जगद्वापी जगत्कर्ता जगत्साक्षी जगत्पतिः चिन्तितार्थप्रदो जिष्णो दासार्हो दशरूपवान् देवकीनन्दन शौरीरहयग्रीवो जनार्दन कन्याश्रवणतारेज्यः पीताम्बरधरो नगः वनमाली पद्मनाभो मृगयासक्तमानसः अश्वरूढः खड्गधारिधनार्जन समुचुकः घनसार्वसन्मज्ज कस्तूरीतिलकोज्ज्वलः सच्चिदानन्दरूपस्य जगन्मङ्गलदायकः यज्ञरूपो यज्ञभोक्ता चिन्मयः परमेश्वरः परमार्थप्रदशान्तः श्रीमान् धोर्दण्डविक्रमः परात्परः परब्रह्मा श्रीविभुर्जगदीश्वरः एवं श्रीवेङ्कटेशस्य नाम्नाम् अष्टोत्तरं पठितां शृण्वन्तां भक्ता सर्वाभीष्टवरप्रदं त्रिसंयमपडे नित्यं सर्वान् कामानवाप्नुयात् इति श्रीवेङ्कटेश्वर अष्टोत्तरशतनामस्तोत्ररत्नं सम्पूर्णम्।